श्रीबलराम कवचम्। दुर्योधन उवाच गोपीभ्यः कवचं दत्तं गर्गाचार्येण धीमता सर्वरक्षाकरं दिव्यं देहि मह्यं महामुने। प्राणवीपाक उवाच स्नात्वा जले क्षौमदरः कुशासनः पवित्रपाणिः कृतमन्त्रमार्जनः स्मृत्वाथ नत्वा बलमच्युताग्रजं सन्धारयेद्धर्मसमाहितो भवेत्। गोलोकधामाधिपतिः परेश्वरः परेषु मां पातु पवित्रकीर्तनः। भूमण्डलं सर्षपवद्विलक्ष्यते यन्मूर्ध्नि मां पातु स भूमिमण्डले। सेनासु मां रक्षतु सीरपाणिः युद्धे सदा रक्षतु मां हली च। दुर्गेषु चाव्यान्मूसली सदा मां वनेषु सङ्कर्षण आदिदेवः। कलिन्दजावेगहरो जलेषु नीलाम्बरो रक्षतु मां सदाग्नौ। वायौ च रामोऽवतु खेबलश्च महार्णवेऽनन्तवपुः सदा मां। श्रीवासुदेवोऽवतु पर्वतेषु सहस्रशीर्षा च महाविवादे। रोगेषु मां रक्षतु रौहिणेयो मां कामपालोऽवतु वा विपत्सु। कामात् सदा रक्षतु धेनुकारिः क्रोधत् सदा मां द्विविधप्रहारी। लोभात् सदा रक्षतु बल्वलारिर्मोहात् सदा मां कीलमागधारिः। प्रातः सदा रक्षतु वृष्णिधूर्यः प्राह्णे सदा मां मथुरापुरेन्द्रः। मध्यन्दिने गोपसखः प्रपातु स्वराट्पराह्नेऽवतु मां सदैव। सायं फणीन्द्रोऽवतु मां सदैव परात्परो रक्षतु मां प्रदोषे। पूर्णे निशीथे च दुरन्तवीर्यः प्रत्यूषकालेऽवतु मां सदैव। विदिक्षु मां रक्षतु रेवतीपतिः दिक्षु प्रलम्बारीरथो यदुद्वः। ऊर्ध्वं सदा मां बलभद्र आरात् तथा समन्ताद्बलदेव एव हि। अन्तः सदा व्यात्पुरुषोत्तमो बहिः नागेन्द्रलीलोऽवतु मां महाबलः। सदान्तरात्मा च वसन् हरिः स्वयं प्रपातु पूर्णः परमेश्वरो महान्। देवासुराणां भयनाशनं च हुताशनं पापचयेन्धनानां। विनाशनं विघ्नघटस्य विधि सिद्धासनं वर्मवरं बलस्य। इति श्रीगर्गसंहितायां बलभद्रखण्डे श्रीबलरामकवचं सम्पूर्णम्।